ॐ श्रीगणेशाय नमः श्रीगणेश पञ्चरत्नस्तोत्रं सरागलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गिरा गुरुं श्रिया हरिं जयन्ति यत्पदाचक नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुजाप्रेमोददानभास्करं करीन्द्रवक्त्रमानतागसङ्गवारणोद्यतं सरीसृपि शबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौ गकारवाच्यमक्षरं प्रकाशमामिष्टदायिनं सकामनं चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकम् नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वराधिलोकनायकं ज्वराधिरोगवारकं निराकृता सुरव्रजम् विकारशून्यमानसै हृदा सदा विभावितम् मुदा नमामि विज्ञपम् श्रमापनोदरक्षयं समाहितां तरात्मनां समाधिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमादवादिपूजितं यमां तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जना पठन्ति ये मुदायुताः भवन्ति ते विताम्पुर प्रगीत वै भवाजवर् चिरायुषोधिकश्रिय सुसूनवो न संशयः इति श्री జగద్గురు శ్రీ సచిదానంద భారతి స్వామి రచితం శ్రీ గణాదిప పంచరత్నం సంపూర్ణం నా వీడియో కనుక నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ గణేశాయన మహాని కామెంట్ చేయండి